धीमे तन्न सूर्य प्रचोदयात् स्वाहा इदं महाकालाय इदं नमः ॐ सजल सदाय विद्महे प्रचोदयात् स्वाहा इदं नमः ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् स्वाहा सूर्याय इदं नमः जय गुणी भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् स्वाहा इदं सूर्याय इदं नमः ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा इदं सूर्याय इदं नमः ॐ पञ्चवक्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा इदं रुद्राय इदं नमः ॐ पञ्चवक्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा इदं रुद्राय इदं नमः ॐ पञ्चवक्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः ॐ भूर्भुवः स्वाहा क्लीं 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 तत्सवितुर्वरेण्यं भूदेवस्य धीमहि यो नः प्रचोदयात् क्लीं क्लीं नौं स्वाहा इदं महाशक्ते इदं नमः।